श्रीगुरुभ्यो नमः हरिः ॐ हसन्मुखाय विद्महे प्रेमरूपाय धीमहि तन्नो विरजानन्दः प्रचोदयात् ॐ सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयेभ्यस्त्राहिनो देवी दुर्गे देवी नमोऽस्तु ते देवी कवचम् अस्य श्रीचण्डीकवचस्य ब्रह्मा ऋषिः अनुष्टुप्चन्दः चामुण्डादेवता अङ्गन्यासोक्तमातरो बीजं दिग्बन्धदेवतस्तत्त्वं श्रीजगदम्बाप्रीत्यर्थे प्रीत्यर्थे सप्तशतीपाटाङ्गकवचस्तोत्रजपे विनियोगः ॐ नमश्चण्डिकायै मार्कण्डेय उवाच ॐ यद्गुह्यं परमं लोके सर्वरक्षाकरं नृणां यन्न कस्यचिदाख्यातं तन्मे ब्रूहि पितामहः ब्रह्म उवाच अस्ति गुह्यतमं विप्रा सर्वभूतोपकारकं देव्यास्तु कवचं पुण्यं तच्छृणस्व महामुने प्रथमं शैलपुत्री च द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कूष्माण्डेति चतुर्थकम् पञ्चमं स्कन्दमातेति षष्ट्यं कात्यायिनीति च सप्तमं कालरात्रिश्च महागौरीति च अष्टमं नवमं सिद्धिदात्री च नवदुर्गाः प्रकीर्तिताः उक्तान्येतानि नामानि ब्रह्मणैव महात्मना अग्निना दह्यमानस्तु शत्रुमध्ये गतो रणे विषमे दुर्गमे चैव भयार्त्या शरणं गताः न तेषां जायते किञ्चिदशुभं रणसङ्कटे नापदं तस्य पश्यामि शोकदुःखभयं नहि यैस्तु भक्त्या स्मृतं नूनं तेषां रुद्धिः प्रजायते ये त्वां स्मरन्ति देवेशे रक्षसेत्तान्न संशयः प्रेतसंस्था तु चामुण्डा वाराही महिषासना ऐन्द्रीगजसमारूढा वैष्णवी गरुडासना माहेश्वरी वृषारूढा कौमारीशिखिवाहना लक्ष्मीः पद्मासना देवी पद्महस्ता हरिप्रिया श्वेतरूपधरा देवी ईश्वरी वृषवाहना ब्राह्मी हंससमारूढा सर्वाभरणभूषिता इत्येता मातरः सर्वाः सर्वयोगसमन्विताः नानाभरणशोभाड्या नानारत्नोपशोभिताः दृश्यन्ते रतमारूढा देव्यः क्रोधसमाकुलाः शङ्कं चक्रं गदां शक्तिं हलञ्च मुसलायुधं केटकम् तोमरम् चैव परशुम् पाशमेव च कुन्तायुधं त्रिशूलञ्च शार्घमायुधमुत्तमम् दैत्यानां देहनाशाय भक्तानामभयाय च धारयन्त्यायुदानीथं देवान्नाञ्चहिताय वै नमस्तेऽस्तु महारौद्रे महाघोरपराक्रमे महाबले महोत्साहे महाभयविनाशिनि त्राहि मां देवी दुष्प्रेक्षे शत्रूणां भयवर्धिनि प्राच्यां रक्षतु मामैन्द्रि आग्नेयामग्निदेवत दक्षिणेऽवतु वाराहि नैरुत्या खड्गधारिणि प्रतीच्छां रक्षे रक्षेद्वायुव्यां मृगवाहिनी उदीच्छां पातु कौबेरी ईशान्यां शूलधारिणि ऊर्ध्वं ब्रह्माणि मे रक्षे दस्तद्वैष्टमी तत एवं दश दिशो रक्षे चामुण्डा शववाहन जयामि जाग्रतः पातु विजया पातु पृष्ठतः अजिता वामपार्श्वे तु दक्षिणे चा पराजिता रक्षेदु मामूर्नि व्यवस्थिता मालाधरी ललाटे चाब्रुवौ रक्षे यशस्विनी चा त्रिनेत्रा च ब्रुवोर्मध्ये यमघण्टा च नासिके शङ्किनी चक्षुषोर्मध्ये श्रोत्रयोर्ध्वरवासिनी कपोलौ कालिका रक्षेत् कर्णमूले तु शाङ्करी नासिकायां सुगन्धा च उत्तरेष्टे च च चर्चिका अधरे चामृतकला सरस्वती दन्तान् रक्षतु कौमारी कण्ठदेशे तु चण्डिका घण्टिकां चित्रघण्टा च महामाया च तालुके कामाक्षी चिबुकं रक्षेद्वाचं मे सर्वमङ्गला ग्रीवायां भद्रकाली चापृष्टवंशे धनुर्धरी नीलग्रीवा बहिः कण्ठे नलिकां नलकूबरी स्कन्दयोः कड्गिनी रक्षेद् बाहूमे वज्रधारिणी हस्तयोर्दण्डिनी रक्षेदम्बिका चाङ्गुलीस्तता नखाञ्चूलेश्वरी रक्षेत् कुक्षौ रक्षेत् कुलेश्वरी स्तनौ रक्षेन्महादेवी मनश्शोकविनाशिनी हृदये ललिता देवी उदरे शूलधारिणी नाभौ च कामिनी रक्षेद्गुह्यं गुह्येश्वरी तत पूतना कामिका ड्रं गुदे महिषवाहिनी कट्यां भगवती रक्षेज्जानुनी विन्द्यवासिनी जङ्गे महाबला रक्षेत् सर्वकामप्रधायिनि गुल्फयोर्नारसिंही चापादपृष्टे तु तैजसी पादाङ्गुलीषु रक्षेत्युत्पादस्तलवासिनी नखान्दंष्ट्राकराली चा केशाञ्चैर्वूर्ध्वकेशिनी रोमकूपेषु कौमारी त्वचं मागीश्वरी तत रक्तमज्जावसा मेधांसि पार्वती अन्त्राणि मुकुटेश्वरी पद्मावती पद्मकोशे कफे चूडामणिस्तत ज्वालामुखी नखज्ज्वालामेद्यासन्दिशु शुक्रम ब्रह्मी मे रक्षे छत्रेश्वरी तत अहंकार मनो बुद्धि रक्ष मे धर्मचारिणी प्राणपान तथा व्याम सनमेव वज्रहस्ता मे रक्षे च रसेपे च शब्दे स्पर्शे योगिनी सत्त्वं रजस्तमश्चैवा रक्षेन्नारायणी सदा आयो रक्षतु वाराही धर्मं रक्षतु वैष्णवी यशः कीर्तिं च लक्ष्मीञ्च धनं विद्याञ्च चक्रिणी गोत्रमिन्द्राणि मे रक्षेत् पशून्मे रक्ष चण्डिके पुत्रान् रक्षेन् महालक्ष्मीर्भार्यां रक्षतु भैरवी पन्तानां सुपता रक्षेन् मार्गं क्षेमकरी तत राजद्वारे महालक्ष्मिर्विजया सर्वतस्थिता रक्षाहीनं तु यस्तानं वुर्जितं कवचेन तु तत्सर्वं रक्ष मे देवि जयन्ती पापनाशिनी पदमेकं न गच्छे तु कवचेनावृतो नित्यं यत्र यत्रैव यत्र गच्छति तत्र तत्रार्थलाभश्च विजयः सार्वकार्मिकः यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितम् परमैश्वर्यमतुलं प्राप्स्यते भूतले पुमान् निर्भयो जायते मत्स्सङ्ग्रामेश्व पराजितः त्रैलोके तु भवेत् पूजं कवचेनावृतः पुमान् इदं तु देव्या कवचं देवानामपि दुर्लभम् यः पठेत् प्रयतो नित्यं दैवी कला भवेत् तस्या त्रैलोकेष्वपराजितः जीवे द्वश्यशतं सागरमप्रममृत्युविवर्जितः नश्यन्ति व्यादयः सर्वे लूता विस्फोटकादयः स्थावरं जङ्गमं चैव कृत्रिमं चापि यद्विषम् अविचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले भूचराः केचराश्चैव जलजाश्चोपदेशिकाः सहजा कुलजामालाः शाकिनी डाकिनी तता अन्तरिक्षचरा घोरा डाकिन्यश्च महाबलाः ग्रहभूतपिशाचाश्चा यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेतालाः कूष्माण्डाभैरवादयः नश्यन्ति दर्शनात् कवचे हृदि संस्थिते मानो नतिर्भवेद्राज्ञास्तेजो वृद्धिं करं परं यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले जपे सप्तशती चण्डी कृत्वा तु कवचं पुरा यावद्भूमण्डलं दत्ते सशैलवनकाननं तावत् मेधीन्यां सन्ततिः पुत्रपौत्रिकी देहां ते परमं स्थानं यत्सुरैरपि दुर्लभम् प्राप्नोति पुरुषो नित्यं महामाया प्रसादतः लभते परमं रूपेण शिवेन सह मोदते प्राप्नोति पुरुषो नित्यं महामाया प्रसादतः लभते परमं रूपं शिवेन सह मोदते प्राप्नोति पुरुषो नित्यं महामाया प्रसादतः लभते परमं रूपं शिवेन सह मोदते इति वाराः हरिहरब्रह्मविरचितं देव्या कवचम् ॐ सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयेभ्यस्त्राहिनो देवि दुर्गे देवि नमोऽस्तु ते सर्वं श्री जगदम्भार्पणमस्तु